నారాయణీయం దశకం 26. ఇంద్రద్యుమ్నః పాండ్యకండాధిరాజः స్వద్భక్తాత్మా చంద్రనాద్రౌ కదాచిత్ త్వత్సేవాయాం అగ్నిధీరాలు లోకే నైవాగస్త్యం ప్రాప్తమాతిథ్యకామం కుంభోద్భూతి సంవృతః క్రోధక్బారः స్తబ్దాత్మా త్వం హస్తి భూయం భజేతి సత్వాథైనం ప్రత్యగాత్ సోపి లేభే హస్తేంద్రత్వం త్వస్మృతి వ్యక్తిధన్యం దుగ్ధాంబోధేర్మధ్యభాజి త్రికూటే క్రీడం శైలే యూథపోయం వసాభిః సర్వాన్ జంతూనత్యవర్తిష్టవకశక్త్యా त्वद्भक्तानां कोत्र नोत्कर्षलाभः स्वेन स्तेम्ना दिव्यदेशत्वशक्त्या सोऽयं खेथान प्रजानन् कदाचित् शैलप्रान्ते घर्मतान्तः सरस्यां यूथैः सार्धं त्वत्प्रणन्नोभिरेमे हुहुस्तावद्देवलस्यापि शापात् ग्राहीभूतस्तज्जले वर्तमानः जग्राहैनं हस्तिनं पाददेशे शान्त्यर्थं हि श्रान्तिदोषि स्वकानम् त्वत्सेवाय वैभावद्दुर्निरोधं युध्यन्तं तं वत्सराणां सहस्रं प्राप्ते काले त्वत्पदैकाग्र्यसिद्ध्यै न क्रान्तुं हस्तिवर्यं यथास्त्वम् आर्तिव्यक्तप्राक्तनज्ञानभक्तिः शुण्डोत्क्षिप्तैः पुण्डरीकैः समर्चन् पूर्वाभ्यस्त्वं निर्विशेषात्मनिष्ठं स्तोत्रं श्रेष्ठं सोन्वगादिपरात्मन् श्रुत्वा स्तोत्रं निर्गुणस्थं समस्तं ब्रह्मेशादैर्नाहमित्यप्रयाते सर्वात्मा त्वं भूरि कारुण्यवेगात् ताक्षारूढः प्रेक्षितो भूः पुरस्तात् हस्तेन्द्रं तं हस्तपद्मेन धृत्वा चक्रेण त्वं नक्रवर्यं व्यधारीः गन्धर्वेऽस्मिन् मुक्तशापे सहस्ति त्वत्सारूप्यं प्राप्य देदीप्यते स्म एतत् वृत्तं त्वां च मां च प्रगेयो गायेत्स्योऽयं भूयसे श्रेयसे स्यात् युत्युक्त्वैनं तेन सार्धं गतस्त्वं धिष्ण्यं विष्णो पाहि वातालयेसि नारायण अखिल गुरो भगवन् नमस्ते।